ओम श्री परमात्मने नमः श्री मद्भगवत गीता अथ दशमो अध्यायः श्री भगवान उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेहं प्रीयमाणाय वक्ष्यामि हितकम्यया न मे विदुः सुरगणा प्रभवं नाम हर्षय अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मां जमनादिं च वित्ते लोकमहेश्वरम् असम्मोढः समर्त्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः शमा सुखं दुःखं भवो अभावो भयं च भयमेव च अहिंसा समता तुष्टेस्तपो दानं यशो यश भवन्ते भावा भूतानां मत्त एव पृथग्विदा महर्षयः सप्त पूर्वे चत्वारो मनवस्तता मद्भावा मानसा जाता येषां लोक इमा प्रजा एतं विभूतिं योगं च मम यो वित्ति तत्त्वत सो विकम्पेन योगेन युज्यते नात्र संशय अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्विता मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रेतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहमज्ञानजं तमः नाशयम्यात्मभावस्तो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्त्वा मृषया सर्वे देवर्षि नारदस्तथा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतादृतं मन्ये यन्मं वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानव स्वयमेवात्मनात्मानं वित्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुर्मर्हस्य शेषेण दिव्यायात्मा विभूतय याभिर्विभूतिभिर्लोकान्निमांस्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगैस्त्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथयः तृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्यायात्मविभूतय प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थित अहमादिश्च मद्यं च भूतानामन्त एव च आदित्यानामहं विष्णोर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मे नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोदसां च मोख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि सागर महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालय अश्वत्थः सर्ववृक्षाणां
देवर्षीणां च नारद गंधर्वाणां चित्ररथ सिद्धानां कपिलो मुने उच्चैशव समश्वानां विद्धि माम अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् त्वजनश्चास्मि कन्दर्प सर्पाणामस्मि वासुके अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणामर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रावृतामहं जषाणां मकरश्चास्मि श्रोतसामस्मि जह्नवी सर्गाणामादिरन्तश्च मद्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यताम् कीर्तिशीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्सामा तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोः मृतूनां कुसुमाकर द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णेनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्याच कवीनामुशना कवि दण्डोदमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ते विना यत्स्यान् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परं तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छ त्वं मम तेजोशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टव्याहमिदं कृष्ण मेकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः।